ध्यान प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यान हनुमत प्रियम्। पंचवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। दूरवन्तु वानरं वक्त्रं कोटिसुरसमप्रभं दंष्ट्राकरालवदनं भ्रुकुटिकुटिलेक्षणम्। सहस्रैव दक्षिणवक्त्रं नारसिंहं महाद्भुतम्। अत्युग्रतेजोवपुषं भीषणं भयनाशनम्। पश्चिमकारुणवक्त्रं वक्रतुण्डं महाबलम्। सर्वनागप्रशमनं विषुभूतादिक्रन्दनम्। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम्। पातालसिंहवेतालज्वररोगादिकृन्तनम्। पूर्वं हयाननं घोरं दानवान्तकरं परमम्। येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरम्। जघान शरणं तत्स्यात् सर्वशत्रुहरं परम्। ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम्। त्रिशूलं खट्वाङ्गं पाशमं कुशपर्वतम्। मुष्टिकौमोदकीं वृक्षं धारयन्तं कमण्डलुम्। बिन्दिपालं ज्ञानमुद्रां दशभिर्मूनिपुङ्गवम्। एतान्यायुधजालानि धारयन्तं भजाम्यहम्। दक्षिणवक्त्रं नारसिंहं महाद्भुतम्। अत्युग्रतेजोवपुषं भीषणं भयनाशनम्। प्रेतासनोपविष्टं सर्वाभरणभूषितं दिव्यमाल्याम्बरधर दिव्यगन्धानुलेपनम्। ओ सर्वाश्चर्यमय देव हनुमन् विश्वतोमुखम्। पश्चास्यमच्युतं नेकविचित्रवर्णं वक्त्रम्। शशाङ्कशहरं कपिराजवयम्। पीताम्बरादिमुकुटे रूपशोभिताङ्ग। पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि। मर्कटेशं महोत्साहं सर्वशत्रुहरं परम्। शत्रुसंहर मा रक्ष श्रीमन्नापदमुद्धर। ॐ हरिमर्कटमर्कट मन्त्रमिदं परिलिख्यति लिख्यति वामतले। यदि नश्यति नश्यति शत्रुकुलम्। यदि मुश्चति मुश्चति वामलता। दक्षिणवक्त्रं नारसिंहं वहन्तम्। अथ ध्यान प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यान हनुमत प्रियम्। पंचवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। दूरवन्तु वानरं वक्त्रं कोटिसुरसमप्रभम्। दंष्ट्राकरालवदनं
भ्रुकुटीकुटिलेक्षणम् तस्यैव दक्षिणवक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोवपुषं भीषणं भयनाशनम् पश्चिमकारुणवक्त्रं वक्रतुण्डं महाबलम् सर्वनागप्रशमनं विषुभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम् पातालसिंहवेतालज्वररोगादिकृन्तनम् पूर्वं हयाननं घोरं दानवान्तकरं परमम् येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरम् जघान शरणं तत्स्यात् सर्वशत्रुहरं परम् ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् त्रिशूलं खट्वाङ्गं पाशमं कुशपर्वतम् मुष्टिकौमोदकीं वृक्षं धारयन्तं कमण्डलुम् विन्दिपालं ज्ञानमुद्रां दशभिर्मोनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् तत्शरवक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोवपुषं भीषणं भयनाशनम् प्रेतासनोपविष्टं सर्वाभरणभूषितं दिव्यमाल्याम्बरधर दिव्यगन्धानुलेपनम् ओ सर्वाश्चर्यमय देव हनुमन् विश्वतोमुखम् पश्चास्यमच्युतं नेकविचित्रवर्णं वक्त्रम् शशाङ्कशहरं कपिराजवयम् पीताम्बरादिमुकुटे रूपशोभिताङ्ग पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मर्कटेशं महोत्साहं सर्वशत्रुहरं परम् शत्रुसंहर मा रक्ष श्रीमन्नापदमुद्धर ॐ हरिमर्कटमर्कट मन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलम् यदि मुश्चति मुश्चति वामलता तत्शिरवक्त्रं नारसिंहं वहन्तम् अथ ध्यानप्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यान हनुमत प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् दूरवन्तु वानरं वक्त्रं कोटिसुरसमप्रभम् दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम् तस्यैव दक्षिणवक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोवपुषं भीषणं भयनाशनम् पश्चिमकारुणवक्त्रं वक्रतुण्डं महाबलम् सर्वनागप्रशमनं विषुभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम् पातालसिंहवेतालज्वररोगादिकृन्तनम् पूर्वं हयाननं घोरं दानवान्तकरं परमम्
येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरम् जघान शरणं तत्स्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् त्रिशूलं खट्वाङ्गं पाशमं कुशपर्वतम् मुष्टिकौमोदकीं वृक्षं धारयन्तं कमण्डलुम् विन्दिपालं ज्ञानमुद्रां दशभिर्मूनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् तत्क्षणमप्पं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् प्रेतासनोपविष्टं सर्वाभरणभूषितं दिव्यमाल्याम्बरधर दिव्यगन्धानुलेपनम् ओ सर्वाश्चर्यमय देव हनुमन् विश्वतोमुखम् पश्चास्यमच्युतं नेकविचित्रवर्णं वक्त्रम् शशाङ्कशहरं कपिराजवयम् पीताम्बरादिमुकुटे रूपशोभिताङ्ग पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मर्कटेशं महोत्साहं सर्वशत्रुहरं परं शत्रुसंहर मा रक्ष श्रीमन्नापदमुद्धर ॐ हरिमर्कटमर्कट मन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलम् यदि मुश्चति मुश्चति वामलता तत्शिरवन्तं नारसिंहं वहन्तम् अथ ध्यान प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यान हनुमत प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् दूरवन्तु वानरं वक्त्रं कोटिसुरसमप्रभम् दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम् सहस्रैव दक्षिणवक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमकारुणवक्त्रं वक्रतुण्डं महाबलम् सर्वनागप्रशमनं विषुभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम् पातालसिंहवेतालज्वररोगादिकृन्तनम् पूर्वं हयाननं घोरं दानवान्तकरं परमम् येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरम् जघान शरणं तत्स्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् त्रिशूलं खट्वाङ्गं पाशमं कुशपर्वतम् मुष्टिकौमोदकीं वृक्षं धारयन्तं कमण्डलुम् विन्दिपालं ज्ञानमुद्रां दशभिर्मूनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् तत्क्षणमप्पं नारसिंहं
पाशुपतम् अत्युग्रतेजोवपुषं भीषणं भयनाशनम् प्रेतासनोपविष्टं सर्वाभरणभूषितं दिव्यमाल्याम्बरधर दिव्यगन्धानुलेपनम् ओ सर्वाश्चर्यमय देव हनुमन् विश्वतोमुखम् पश्चास्यमच्युतं नेकविचित्रवर्णं वक्त्रम् शशाङ्कशहरम् कपिराजवयम् पीताम्बरादिमुकुटैरूपशोभिताङ्ग पिङ्गाक्षमाद्यमनिशम् मनसा स्मरामि मर्कटेशं महोत्साहं सर्वशत्रुहरं परं शत्रुसंहर मा रक्ष श्रीमन्नापदमुद्धर ॐ हरिमर्कटमर्कट मन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलम् यदि मुश्चति मुश्चति वामलता सूपदक्षिणवक्त्रम् कालिसिंहं वहन्तं